ॐ नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अथ एकादशोऽध्यायः। मैत्रेय उवाच चरमः सद्विशेषाण मनेको संयुतः सदा परमाणुः सविज्ञेयो नृणामैक्यभ्रमो यतः सत एव पदार्थस्य स्वरूपावस्थितस्य यत् कैवल्यं परममहान् न विशेषनिरन्तरः। एवं कालोऽप्यनुमितः सौक्ष्मे स्थौल्ये च सत्तमा संस्थानभुक्त्या भगवान् न व्यक्तो व्यक्तभुग्विभुः सकालः परमाणुर्वै यो भुङ्क्ते परमाणुताम् सतो विशेषभुक्त्यस्तु सकालः परमो महान्। अणोर्तो परमाणु स्यात् त्रसरेणुस्त्रयस्मृतः जालार्करश्म्यवगतः खमेवानुपतन्नगात् त्रसरेणुत्रिकं भुङ्क्ते यः कालः स त्रुटिस्मृतः शतभागस्तु वेदः स्यात् स्त्रैस्त्रीविस्तुलवस्मृतः निमेषस्त्रीलवो ज्ञेय आम्नातस्ते त्रयक्षणः क्षणान् पञ्चविधो काष्ठां लघुता दश पञ्च च लघूनि वैषमम्नात दश पञ्च च नाडिका ते द्वे मुहूर्तः प्रहर षड्यामः सप्तवा नृणाम् द्वादशार्धफलोन्मानं चतुर्भिश्चतुरङ्गुलैः स्वर्णमासैः कृतच्छिद्रं यावत् प्रस्थजलप्लुतं यामाश्चत्वारश्चत्वारो मर्त्यानामहनियुवे पक्षः पञ्चदशाहानि शुक्लः कृष्णः समानद तयोः समुच्चयो मासः पितॄणां तदहरनिशं दौतावृतो षडयनं दक्षिणं चोत्तरं दिवि अयने चाहनि प्राहुर्वत्सरो द्वादश स्मृतः संवत्सरशतं नृणां परमायुर्निरूपितं ग्रक्षताराचक्रस्थः परमाणुवादिना जगत् संवत्सरावसानेन पर्येत्य निमिषो विभुः संवत्सरः परिवत्सरः इडावत्सर एव च अनुवत्सरो वत्सरश्च विदुरैवं प्रभाष्यते यः सृज्य शक्तिमुरुधो श्वसयन् स्वशक्त्या पुंसो भ्रमाय दिविधावति भूतवेदः कालाख्यया गुणमयं कृतभिर्वितन्वं तस्मै बलिं हरतवत्सरपञ्चकाय। विदुर उवाच पितृदेवमनुष्याणां मायोः परमिदं स्मृतं परेषां गतिमा चक्ष्व यस्योकल्पादवैर्विदः भगवान् वेदकालस्य गतिं भगवतो ननु विश्वं विचक्षते धीरा योगराद्धेन चक्षुषा। मैत्रेय उवाच कृतं त्रेता द्वापरं च कलिश्चेति चतुर्युगं दिव्यैर्द्वासवैर्वर्षैर्सावधान निरूपितं कृतं त्रेता द्वापरं च कलिश्चेति चतुर्युगं दिव्यैर्द्वादशभिर्वर्षैः सावधानं निरूपितं चत्वारि त्रीणि द्वे चैकं कृतादिषु यथाक्रमं संख्यातानि सहस्राणि द्विगुणानि शतानि च
सन्ध्यां सयोरन्तरेण यः कालः शतसंख्ययोः तमेवाहुर्युगं तज्ज्ञा यत्र धर्मो विधीयते। धर्मश्चतुष्पान् मनुजान् कृतेषामनुवर्तते स एवान्येष्वधर्मेण वेति पादेन वर्धत। त्रिलोक्यायुगसहस्रं बहिराब्रह्मणो दिनं तावत्तेव निशातात यन्निमीलति विश्वसृक्। निशावसानारब्धो लोककल्पोऽनुवर्तते यावद्दिनं भगवतो मनुन्भुञ्जंश्चतुर्दश। स्वं स्वं कालं मनुर्भुङ्क्ते साधिकामेकसप्ततिं मन्वन्तरेषु मनवश तद्वंश्या ऋषयः सुराः भवन्ति चैव युगपद सुरेशाश्चानुये च तान्। एष दैनन्दिनः सर्वो ब्राह्मस्त्रैलोक्यवर्तनः तिर्यं नृपितृदेवानां सम्भवो यत्र कर्मभिः। मन्वन्तरेषु भगवान् बिभ्रत्सत्वं स्वमूर्तिभिः मन्वादिभिरिदं विश्वमवत्योदितपौरुषः तमो मात्रामुपादाय प्रतिसंवृद्धविक्रमः कालेनानुगताशेष आस्ते तूष्णीं दिनात्यये त्वमेवान्वपीडीयन्ते लोका भूरादयस्त्रयः निशायामनुवृत्तायां निर्मुक्तः शशिभास्करं त्रिलोक्यां दह्यमानायां शक्त्या सङ्कर्षणाग्निना यन्त्युष्मणामहर्लोकात् जनं मृग्वादयोर्दिताः तावत् त्रिभुवनं सद्य कल्पान्तैदितसिन्धवः प्लावयन्त्युत्कटाटोप चण्डवातेरितोर्मयः अन्तः स तस्मिन् सलिलम् आस्तेऽनन्तासनो हरिः योगनिद्रा निमीलाक्षः स्तूयमानो जनालयैः। एवं विधैरहोरात्रैः कालगत्योपलक्षितैः अपक्षितमिवास्यापि परमायुर्वयः शतं। यदर्धमायुषस्तस्य परार्धमभिधीयते पूर्वः परार्धोपक्रान्तो यपरोऽद्य प्रवर्तते। पूर्वस्यादौ परार्धस्य ब्राह्मो नाम महानबुध कल्पो यत्राभवद् ब्रह्म शब्दब्रह्मेति यं विदुः तस्यैव चान्ते कल्पो बुध यं पाद्ममविचक्षते यद्धरिर्नाभिसरस आसील्लोकसरोरुहम्। अयं तु कथितः कल्पो द्वितीयस्यापि भारत वाराह इति विख्यातो यत्रासीत् शूकरो हरिः। कालोऽयं द्विपरार्धाख्यो निमेष उपचर्यते अव्याकृतस्यानन्तस्य अनादिर्जगदात्मनः। कालोऽयं परमाणुवादिर्द्विपरार्धान्त ईश्वरः नैवेशितुं प्रभुर्भूम्ना ईश्वरो धाम मानिना विकारैः सम्मितो युक्तैर्विशेषादिविरावृतः अंडकोशो बहिरयं 50,000,000,000विस्तृतः दशोत्तराधिकैर्यत्र प्रविष्टः परमाणुवत् लक्ष्यतेऽन्तर्गताश्चान्ये कोटिशो यण्डराशयः। तदाहुरक्षरं ब्रह्म सर्वकारणकारणं विष्णोर्धाम परं साक्षात् पुरुषस्य महात्मनः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे एकादशोऽध्यायः।